शुभ मध्याह्नः। अधुना वयं शब्द रूप प्रकरण भागे अजन्त पुल्लिंग शब्दाः ईकारान्त पुल्लिंग शब्दः सखा पश्यामः। अर्थ मित्र एकवचनं द्विवचनं बहुवचनं अत्र प्रथमा द्वितीया तृतीया चतुर्थी पंचमी षष्ठी सप्तमी संबोधना विभक्तया अहं लिखितवती। सखा सखायौ सखायः प्रथमा सखायं सखायौ सखीना द्वितीया सख्या सखीभ्यां सखीभिः तृतीया सख्ये सखीभ्यां सखीभ्यः चतुर्थी सख्युः सखीभ्यां सखीभ्यः पंचमी सख्युः सख्योः सखीनां षष्ठी सख्यो सख्ययोः सखीषु सप्तमी हे सखे हे सखायो हे सखायः इति संबोधन। अत्र वयम् अजन्तपुल्लिङ्ग शब्दामध्ये ईकारान्त सुधी शब्द अर्थं बुद्धिमान् पश्यामः। पश्यतु प्रथमा द्वितीया तृतीया चतुर्थी पंचमी षष्ठी सप्तमी संबोधना विभक्तयः। अत्र अहम् एकवचनं द्विवचनं तथा बहुवचनं लिखितवती। सुधी अर्थं बुद्धिमान् परन्तु एतत् किं शब्दः कः शब्दः अस्ति पुल्लिङ्गशब्दः अस्ति। सुधीः सुधीयौ सुधीयः प्रथमा सुधीयं सुधीयौ सुधीयः द्वितीया सुधीया सुधीभ्यां सुधीभिः तृतीया सुधीये सुधीभ्यां सुधीभ्यः चतुर्थी सुधीयः सुधीभ्यां सुधीभ्यः पञ्चमी सुधीयः सुधीयोः सुधीनां षष्ठी सुधीः सुधीयोः सुधीषु सप्तमी हे सुधी हे सुधीयौ हे सुधीयः इति संबोधन। एषः शब्दः क्वचित् उपयोगः क्रियते सर्वत्र एतत् क्वचित् उपयोगः एव क्रियते। सुधी सुधी सुधयः सर्वे अपि जानन्ति वा एषः शब्दः पञ्चवारम् उक्त्वा तदनन्तरं दशवारं लिखन्तु। समाप्तम्। शुभमध्याह्नः। अद्य अजन्तपुल्लिङ्गशब्दाः पश्यामः। कर्तृ रूपारान्त पुल्लिङ्गशब्दः अर्थ कर्ता। अत्र पश्यतु प्रथमा विभक्ति कर्ता कर्तारौ कर्तारः। द्वितीया विभक्ति कर्तारं कर्तारौ कर्तॄन। तृतीया विभक्ति कर्त्रा कर्तृभ्यां कर्तृभिः। चतुर्थी विभक्ति कर्त्रे कर्तृभ्यां कर्तृभ्यः। पञ्चमी विभक्ति कर्तुः कर्तृभ्यां कर्तृभ्यः। षष्ठी विभक्ति कर्तुः कर्त्रोः कर्तॄणां। सप्तमी विभक्ति कर्तरि कर्त्रोः कर्तृषु। संबोधना विभक्ति हे कर्तः हे कर्तारौ हे कर्तारः। वक्तृ शब्दः पश्यामः। वक्तृ अर्थं वक्ता वक्ता वक्तारौ वक्तारः वक्तारं वक्तारौ वक्तॄन् वक्त्रा वक्तृभ्यां वक्तृभिः वक्त्रे वक्तृभ्यां वक्तृभ्यः वक्तृः वक्तृभ्यां वक्तृभ्यः वक्तृः वक्त्रोः वक्तॄणां वक्तरि वक्त्रोः वक्तृषु। हे वक्तः हे वक्तारौ हे वक्तारः। अधुना श्रोतृशब्दः पश्यामः। श्रोतृशब्दः अर्थं श्रोता।
श्रोता श्रोतारौ श्रोतारः प्रथमा, श्रोतारं श्रोतारौ श्रोतृन् द्वितीया, श्रोत्रा श्रोतृभ्यां श्रोतृभिः तृतीया, श्रोत्रे श्रोतृभ्यां श्रोतृभ्यः चतुर्थी, श्रोतृः श्रोतृभ्यां श्रोतृभ्यः पञ्चमी, श्रोतुः श्रोत्रोः श्रोतॄणां षष्ठी, श्रोतरी श्रोतृः श्रोतृषु सप्तमी, हे श्रोतः हे श्रोतारौ हे श्रोतारः इति संबोधना। अन्येकं शब्दम् अधुना क्रेतृशब्द, क्रेता क्रेतारौ क्रेतारः प्रथमा, क्रेतारं क्रेतारौ क्रेतॄन् द्वितीया, क्रेत्रा क्रेतृभ्यां क्रेतुभिः तृतीया, क्रेत्रे क्रेतृभ्यां क्रेतृभ्यः चतुर्थी, क्रेतुः क्रेतॄणां क्रेतृः क्रेतृभ्यां क्रेतृभ्यः पञ्चमी, क्रेतुः क्रेत्रोः क्रेतॄणां षष्ठी, क्रेतरी क्रेत्रोः क्रेतृषु सप्तमी, हे क्रेतः हे क्रेतारौ हे क्रेतारः इति संबोधना। क्रेतृ अर्थं खरीदने वाला। अधुना गृहपाठम् अहं ददामि। सवितृशब्द भ्रातृशब्द पितृशब्द तथा दातृशब्द, भवन्तः सर्वे गृहे शब्द एताः शब्दाः गृहे कुर्वन्तु। रुकारान्तपुल्लिङ्गशब्दाः अधुना समाप्ताः।